अर्जेंटीना दलेन 36 वर्षान्ते फीफा विश्वचषक स्पर्धा विजयेन सह संसिद्धम् ऐतिह्यम्। अर्जेंटीना दलेन रोमांचक निर्णायक चक्रे पेनल्टी शूटआउट इति नियमेन फ्रांस दलं पराजितम्। लियोनेल मेस्सी जितवान् स्पर्धायाः सर्वश्रेष्ठ क्रीडकस्य गोल्डन बॉल इति पुरस्कारम्। तत्रैव सर्वाधिक अंकान् समर्जयिता फ्रांस दलस्य काइलियान एम्बाप्पे इत्यसौ अपि लब्धवान् गोल्डन बूट इति। लोकसभायां अद्य केन्द्रीय विधिमन्त्री किरेन रिजिजू निरसन संशोधन विधेयकं 20/22 प्रस्तोष्यति। जनजातीय प्रकरण मंत्री अर्जुन मुंडा संविधानानुसूचित जनजात्यात्मकादेश संशोधन विधेयकं प्रस्तोष्यति। राज्यसभायाम् अनेकानि विशिष्टानि विधायि कार्याणि अपि सूचीबद्धानि। अद्य प्रभृति देशे आमानयिष्यते सुशासन सप्ताहः। केन्द्रीय मंत्री डॉक्टर जितेन्द्र सिंहोऽद्य नवदेहल्यां प्रशासनस्य ग्रामान् प्रति अभियानस्य प्रारम्भं करिष्यति। अवसरेऽस्मिन् 31 नव प्रशासनिक सेवाः अन्तर्जालेन प्रवर्तेरन्। भारतीय रिजर्व बैंक इति अद्य प्रभृतिः प्रवर्तिष्यते। एतद्वर्षस्य सावरेन गोल्डन बॉन्ड अर्थात् स्वायत्त स्वर्ण बन्धस्य शृङ्खलां तृतीयाम्। निवेशकाः एतन्मासे अद्य प्रभृति 23 दिनाङ्कपर्यन्तं कर्तुं शक्यन्ति स्वर्ण निवेशम्। अन्तर्जाल माध्यमेन निवेशकेभ्यो मूल्ये अवकाशः। यूक्रेन देशस्य राष्ट्रपतिः व्लादिमीर जेलेन्स्की अभिब्रवीत् यद् यूक्रेन देशः कस्मापि रक्षाभियानाय सन्नद्धः। अथाप्यभिहितं यद् यूक्रेन देशस्य सीमारक्षणमस्ति प्राथमिकता। पश्चिमवर्ती देश प्रभाविता वायुरक्षात्मक व्यवस्थां प्रापयितुं कृतं निवेदनं। रूसस्य राष्ट्रपतिः पुतिनः अद्य बेलारूसस्य यात्रायै अपि गन्तुम् अर्हति। अभिवादये, अहमस्मि ते प्रकाशः। अत्र भवतां प्रियप्रेक्षकाणां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ इदानीं वार्ताः विशदयः। महदर्षम् अर्जेंटीना दलेन 36 वर्षान्ते फीफा विश्वचषक स्पर्धा विजयेन सह संसिद्धम् ऐतिह्यम्। अर्जेंटीना दलेन रोमांचक निर्णायक चक्रे पेनल्टी शूटआउट इति नियमेन फ्रांस दलं पराजितम्। लियोनेल मेस्सी जितवान् स्पर्धायाः सर्वश्रेष्ठ क्रीडकस्य गोल्डन बॉल इति पुरस्कारम्। तत्रैव सर्वाधिकाङ्कान् समर्जयिता फ्रांस दलस्य काइलियान एम्बाप्पे इत्यसौ अपि लब्धवान् गोल्डन बूट इति। एवं तृतीयः क्रमः अयं यदा विश्वचषक स्पर्धा निर्णयः पेनल्टी शूटआउट इति नियमेन समभवत्। अर्जेंटीना दलं विगतवारं 86 वर्षे स्पर्धामिमां जितवदासीत्। लियोनेल मेस्सी इत्यस्य च अयं प्रथमः विश्वचषकः। अर्जेंटीना तृतीयम् अथ सर्वाधिकवारं विजेतृदलेषु विश्वस्य चतुर्थं दलं वर्तते। अर्जेंटीना दलस्य विजये प्रधानमंत्री नरेंद्र मोदी ट्वीट माध्यमेन अर्जेंटीनायै वर्धापनानि प्राह। एषा सर्वासु रोमांचक पादकन्दुक क्रीडासु अन्यतमत्वेन स्मरिष्यति। स्पर्धा विजेतृत्वेन अर्जेंटीना दलाय बहुशो वर्धापनानि। ते हि सम्पूर्ण स्पर्धायां भद्रं प्रदर्शनमकुर्वन्। उत्तम विजयेन अर्जेंटीना देशस्य मेसी इत्यस्य च लक्षाधिकाः भारतीयाः प्रशंसकाः प्रसन्नाः सन्ति। संसदः शीतकालीन सत्रे अनेकानि विशिष्टानि विधायि कार्याणि सूचीबद्धानि सन्ति। लोकसभायां केन्द्रीय विधिमन्त्री किरेन रिजिजूः निरसन संशोधन विधेयकं 20/22 प्रस्तोष्यति अद्य। तत्रैव विदेशमन्त्री डॉक्टर एस जयशंकरः अपि समुद्रे जलदस्युता रोधि विधेयकं 19/2000 चर्चायै पारणं कर्तुं प्रस्तोष्यति। जनजातीय प्रकरण मंत्री अर्जुन मुंडा संविधानानुसूचित जनजात्यात्मकादेश संशोधन विधेयकमपि प्रस्तोष्यति। रविवासरे पूर्वोत्तर राज्ययोः यात्राक्रमे प्रधानमंत्री नरेंद्र मोदी मेघालयस्य अनन्तरं त्रिपुरा राज्यं प्राप्तवान्। तत्र प्रधानमंत्री 50,300 कोटि मितात्मक रूप्यकाणां विकास परियोजनानाम् उद्घाटनं कृतवान्। श्री मोदी प्रधानमंत्री आवास योजना नगरीयस्य प्रधानमंत्री आवास योजना ग्रामीणस्य च अंतर्गतं लाभार्थिभ्यः नैकेभ्यः गृह प्रवेश कार्यक्रमस्य
शुभारम्भं कृतवान्। योजनायाः अस्याः अन्तर्गतं 400-300-कोटिमितात्मकरूप्यकाणां धनराशिना 5,000,200,000 संख्याकानि गृहाणि निर्मितानि, यानि लाभार्थिभ्यः प्रदत्तानि। सहैव प्रधानमन्त्री आनन्दनगरे स्टेट इंस्टीट्यूट ऑफ होटल मैनेजमेंट इत्येतस्य संस्थानस्य अगरतला गवर्नमेंट डेंटल कॉलेज इत्येतस्य च शासकीय दत्त चिकित्सकालयस्य च उद्घाटनं कृतवान्। एतस्मिन् अवसरे प्रधानमन्त्रिणा उक्तं यदनेन त्रिपुरा राज्यस्य युवजनाः अत्रैव चिकित्सकोपाधिं प्राप्तुमर्हन्ति। सहैव प्रधानमंत्री ग्रामीण मार्ग योजनायाः अन्तर्गतं 30,200 किलोमीटर मितात्मक दैर्घ्यात् अधिक दैर्घ्यस्य 32 मार्गाणाम् आधारशिलां प्रधानमंत्री स्थापितवान्। अत्रावसरे प्रधानमन्त्रिणा उक्तं यत् त्रिपुरायाः माध्यमेन साम्प्रतं पूर्वोत्तर भारतम् अन्ताराष्ट्रिय व्यापारस्य दिशायामपि अग्रे प्रवर्धते। अब तो त्रिपुरा के जरिए नॉर्थ ईस्ट इंटरनेशनल ट्रेड का भी एक गेटवे बन रहा है। अगरतला अखौरा रेलवे लाइन से व्यापार का नया रास्ता खुलेगा। इसी तरह भारत, थाईलैंड, म्यांमार हाईवे जैसे रोड इंफ्रास्ट्रक्चर के जरिए नॉर्थ ईस्ट दूसरे देशों के साथ संबंधों का द्वार भी बन रहा है। अगरतला में महाराजा वीर विक्रम एयरपोर्ट पर भी इंटरनेशनल टर्मिनल बनने से देश विदेश के लिए कनेक्टिविटी आसान हुई है। इससे त्रिपुरा नॉर्थ ईस्ट के लिए महत्वपूर्ण लॉजिस्टिक्स हब के रूप में विकसित हो रहा है। गुजरात विधानसभायाः नवनिर्वाचित विधायकाः द्विदिवसीय सत्रस्य प्रथमे दिवसे अर्थात् अद्य शपथवचांसि ग्रहीष्यन्ति। विधानसभा भवने वडोदरायाः माञ्जलपुर आसनात् विधायकः योगेश पटलः अस्थाय्याध्यक्षस्य रूपेण 82,100 संख्याकेभ्यः विधायकेभ्यः सदनस्य सदस्यतायाः शपथं ग्रहीष्यन्ति। प्राप्त सूचनानुसारं योगेश पटलो अपराह्णे 12 वादने सर्वप्रथमं मुख्यमन्त्रिणं भूपेन्द्र पटेलं, तदनन्तरं रमण लालवोरायै, गणपत वासावायै च विधानसभायाः सदस्यतायाः शपथं ग्राहयिष्यन्ति। अनन्तरं मन्त्रिमण्डलस्य मन्त्रिणः शपथं ग्रहीष्यन्ति। ध्येयमस्ति द्विदिवसीय सत्रस्य द्वितीये दिवसे नूतन विधानसभाध्यक्षस्य चयनं भविष्यति। देहली एनसीआर इत्येतस्मिन् राष्ट्रीय राजधानी क्षेत्रे शैत्यं वर्धितं। सहैव सर्वत्र धूमिका वर्तते। राजधान्याः केषुचित् क्षेत्रेषु घनघूमिका द्रष्टुं शक्यते। प्रातः काले देहली, नोएडा, गाजियाबाद, फरीदाबाद प्रभृतिषु नैकेषु क्षेत्रेषु घनधूमिका आसीत्। अनेन तापमान परिवर्तन कारणेन देहल्यां वायुप्रदूषणमपि वर्धितं। तत्रैव कार्याणि विधीयन्ते। अद्य प्रभृति सकले अपि देशे आरप्स्यमाणे सुशासन सप्ताहे 3,000तः अपि अधिकसेवाः अन्तर्जालीय माध्यमेन सह संयोजयिष्यन्ते। केन्द्रीय कार्मिक लोक वेतन निवृत्ति वेतन मंत्री डॉक्टर जितेन्द्र सिंह अद्य देहल्याः विज्ञान भवने 5 दिवसीयस्य प्रशासनं ग्रामान् प्रति इत्येतस्य अभियानस्य उद्घाटन कार्यक्रमे देशस्य जनपदाधिकारिभिः प्रदत्ताः 20,100 संख्याकाः सेवाः अंतर्जाल माध्यमेन संयोजयिष्यति। अवधेयमस्ति जनावेदनानां निवारणार्थं सेवा प्रदाने संशोधनार्थं च एतत् अभियानं देशस्य सर्वेषु जनपदेषु, राज्येषु, केन्द्रशासित प्रदेशेषु च आयोजयिष्यते। एतस्मिन् अभियाने 700तः अपि अधिकाः जनपदाधिकारिणो भागं ग्रहीष्यन्ति। एतद्वर्षस्य वित्तीयवर्षे सकल प्रत्यक्ष कर संग्रहे प्रतिशतं 25.90 मितात्मिका वृद्धिः अभवत्। एतस्मिन् वित्तीयवर्षे कराणां पुनःप्रेषणात् पूर्वं प्रत्यक्ष कराणां सकल संग्रहः 59,600,313 लक्ष कोटि मितात्मक
रूप्यकाणाम् अस्ति। विगतवित्तीयवर्षे एषः करसङ्ग्रहः 50,अधिकैकशतोत्तर-83,000 दशलक्षकोटिमितात्मकरूप्यकाणाम् आसीत्। एतस्य वित्तीयवर्षस्य कृते शुद्ध प्रत्यक्ष कर संग्रहः प्रतिशतं 90.81 मितः वर्धितः। दिसंबर मासस्य 17 दिनाङ्कं यावत् एतस्मिन् वित्तीयवर्षे अग्रिम कर संग्रहः प्रतिशतं 12.8 मिता वृद्धिः अभवत्। एतस्मिन् वित्तीयवर्षे आयकर प्रेषणस्य गत्याम् अपि उल्लेखनीया वृद्धिः अभवत्। महाराष्ट्र विधानसभायाः शीतकालीन सत्रम् अद्य प्रभृति नागपुरे आरप्स्यति। प्रशासनम् एतस्मिन् विधानसभासत्रे लोकायुक्त विधेयकं प्रस्तोष्यति। एतस्य सूचना महाराष्ट्रस्य उपमुख्यमन्त्री देवेन्द्र फडणवीसः प्रदत्तवान्। राज्यस्य मन्त्रिमण्डलोपवेशने एषः निर्णयो विहितः। राज्यस्योपमुख्यमन्त्री देवेन्द्र फडणवीसः उक्तवान् यत् लोकपालमाधृत्य महाराष्ट्रे लोकायुक्तस्य आरम्भसम्बद्धाय अन्ना हजारे समितेः प्रतिवेदनाय सहमति प्रदत्ता। तत्रैव सः उक्तवान् यत् महाराष्ट्रस्य मुख्यमन्त्रिणं मन्त्रिमण्डलं च लोकायुक्तस्य क्षेत्रे आनेष्यति। भ्रष्टाचार निरोधकाधिनियमस्य विधेः अंशः भविष्यति। तथा च लोकायुक्ते सेवानिवृत्त न्यायाधीशैः सह 5 जनानाम् एकं दलं भविष्यति। उपमुख्यमन्त्रिणा इदमपि कथितं विधानमण्डल शीतकालीन सत्रे प्रदेशस्य दुर्बलक्षेत्रैः सह मराठावाड़ा विदर्भयोः विभिन्न प्रकरणेषु चर्चा भविष्यति। भारतीय रिजर्व बैंक इति अद्य प्रभृतिः प्रवर्तिष्यते। एतद् वर्षस्य सावरेन गोल्डन बॉन्ड अर्थात् स्वायत्त स्वर्णबन्धस्य श्रृङ्खलां तृतीयामिमां निवेशकाः एतन्मासे अद्य प्रभृतिः 23 दिनाङ्कं यावत् कर्तुं शक्ष्यन्ति स्वर्णनिवेशम्। एतदर्थं मूलधनं 9,400,500 रूप्यकं प्रतिग्रामं निश्चितं वर्तते। अन्तर्जालमाध्यमेन निवेशकेभ्यः 50 मूल्यात्मकावकाशो भविष्यति। अथ यूक्रेन देशस्य राष्ट्रपतिः व्लादिमीर ज़ेलेन्स्की अब्रवीत् यत् यूक्रेन देशः कस्मापि रक्षावाहनाय सन्नद्धः। एकेन दृश्यश्रव्यचलच्चित्रमाध्यमेन अमुना विहितं यत् यूक्रेन देशस्य सीमारक्षणम् एव प्राथमिकता अस्ति। सहैव अमुना पश्चिमवर्ती देशप्रभाविताः वायुरक्षात्मकव्यवस्थां प्रापयितुं कृतं निवेदनम्। रूसस्य राष्ट्रपतिः पुतिनः अद्य बेलारूसस्य यात्रायै गन्तुमर्हति। एतस्मिन् काले पुतिनः बेलारूसे सम्भावित नवाक्रमणविषये अपि चर्चां कर्तुम् अर्हेत। अफगानिस्ताने राजधानी काबुलात् प्रायः 30 किलोमीटर उत्तरवर्ती सालङ्गे एकस्मिन् इन्धनयाने विस्फोटात् प्रायः 19 जनाः मृताः, 32 च व्रणिताः। प्रान्तस्य प्रवक्ता कथितवान् यत् एतस्मिन् विस्फोटे महिलाः अपि आसन्, बालकाः अपि आसन्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाविर्वार्ताभिः सह पुनरुपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।